नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भारतीय वैज्ञानिकाः इत्यस्य विषयस्य अष्टम भागस्य विषये आलोचनां कुर्मः। अष्टम भागस्य विषयस्य नाम भवति वैज्ञानिकाः पतञ्जलिः। तर्हि अयान्तु विषयारम्भं कुर्मः। भारतीय विज्ञान संस्कृतौ योगशास्त्रस्य जनकः पतञ्जलिः भवति। स च पतञ्जलिः योगदर्शने अमरत्वम् एव प्राप्तवान्। डॉक्टर भगवतीलाल पुरोहितस्य कथनं यत् पतञ्जलेः जन्म मध्यप्रदेशस्य राजधानी भोपालनगरतः प्रायशः किलोमीटर परिमितः नरसिंहमण्डलस्य गोन्दरमऊ इति ग्रामे समभूत्। पतञ्जलिः स्वग्रन्थे स्वग्रामस्य नाम गोर्ना इति अलिखत्। भगवतीलाल पुरोहितस्य मतानुसारं पतञ्जलिः शृङ्गराजस्य पुरोहितः आसीत्। अस्य जन्म शताब्दीद्वयात् प्राक् समभूत्। पतञ्जलिः योगशास्त्रं व्यरचयत्। स यामेव योगक्रियां समादृतवान् तथा योगक्रियया शारीरिक संतुलनात्मिकानुशासनं श्वास प्रश्वास साधने शरीरं पुष्टं निरोगश्च कर्तुं शक्यते। स योगबलेन समग्रमेव विश्वं प्राभावयत्। पतञ्जलि महर्षिः योग विज्ञानं भागचतुष्टयेन व्यभाजयत्। यथा ज्ञानयोगाः, कर्मयोगाः, राजयोगाः, हठयोगाः इति। योगस्याष्टाङ्गानि तेन स्वीकृतानि सन्ति। तानि यम, नियम, आसन, प्राणायाम, प्रत्याहार, ध्यान, धारणा, समाधि इति। तन्मते चित्तवृत्तेः निरोधः एव योगः भवति। योगेन शारीरिक आध्यात्मिकयोः विकासः जायते। योगक्रियायां जड़चेतनाः सर्वेपि संश्लिष्टाः भवन्ति। योगं पूरयितुं प्रकृत्याः सर्वाः शक्तयः सहकुर्वन्ति। एकाग्रता समाधिशक्तिभिः योग संतुलनम् असंभवं भवति। विद्यालये पाश्चात्य शैल्या क्रियमाणानां व्यायाम शारीरिक योगानां मध्ये कश्चन महान् प्रभेदः विद्यते। पाश्चात्य शारीरिक शिक्षायां केवलं
शरीरस्योन्नतिः मांसपेशीनां च वर्धनं कारयितुं शक्यते, किन्तु योगे शरीरात्मनाम् अवयवा परमाणुस्तथा शरीरस्याङ्ग विकासे बलं च प्राप्यते। इदानीं विद्यालये योगशास्त्रस्य महत्त्वं वर्तते, नाम वर्धते। नैकाः वैदेशिकाः भारते विद्यमानस्य योगविज्ञानम् अंगीकृतवन्तः। अंतरिक्षयात्री राकेश शर्मा स्वशरीरक्षमतायाः पराकाष्ठा योगशास्त्रेण अभवत् इति अवोचत्। भारते सर्वे अवताराः ऋषिमुनि साधकादयः साधुरूपकानुशासने निबद्धाः आसन्। श्रीरामं मर्यादा पुरुषोत्तमं तथा श्रीकृष्णं योगेश्वरः इत्यपि वदन्ति। गौतम बुद्ध महावीर जैनौ अपि योग साधनाम् अकुरुताम्। महात्मा गांधी बाल गंगाधर तिलकौ च योगस्य समर्थकौ आस्ताम्। योग शब्दोऽयं युजिरि योजने पृथक्करणे इत्यस्मात् धातोः भावार्थक घञ् प्रत्यये कृते सति निष्पद्यते। तस्य योग शब्दस्यार्थः भवति जोडनं, मेलनं, एकत्रावस्थितिः। योग द्वारा जीवाः अंतःवृत्तिं निरोध्य अनुशासनेन परमात्मानं अनुभवितुं शक्नोति। योग चित्तवृत्तीनां निरोधः अस्मात् परमात्मनोः मेलने च सहायतां करोति। वेदोपनिषत्सु विकीर्तितानां सिद्धान्तानां पतंजलि दार्शनिकरूपं प्रदत्तवान्। जैन बौद्धाश्च योगस्य माहात्म्यम् अंगीचक्रुः। गोरक्षनाथ, कबीर, नानकादयः योगस्य प्रशंसाम् अकुर्वन्। अस्मात् ते स्वेषु काव्येषु योग विषये उपदिदिशुः। स्वामी विवेकानन्दः, शिवानन्दः, योगानन्दः, दयानन्दः इत्यादयः सन्यासिनः अपि योगस्य प्रचार प्रसारं च यूरोपदेशे अकारशुः। अद्यापि यूरोपदेशे अनेकाः योग संस्थाः उद्घाटिताः सन्ति। ताश्च इदानीम् अपि जीवन्ति। महेशयोगिनः सकाशात् योगशिक्षां प्राप्तुं भारतं प्रति वैदेशिकाः समायान्। इत्थमेव पतंजलेः योगस्य महिमा प्राचीनकालादेव अद्यावधिं यावत्
नैरन्तर्येण सर्वत्र सर्वदा प्रचलन् अस्ति। अद्य एतावत् पर्यन्तम् अष्टमभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः नवमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।